नमस्काराः सुहृदः सिद्धान्तकौमुद्याः तिङन्तप्रकरणान्तर्गते अदादिप्रकरणपाठे सर्वेषां स्वागतम् अस्ति। अद्य 35-अधिक-200तमः पाठः प्रारभ्यते। विगते पाठे शीं स्वप्ने इति धातोः रूपाणि स्थाने स्थाने साधयित्वा सर्वेषु लकारेषु निगदितानि। ततः अग्रे ग्रन्थः अस्ति अथ कौत्यन्ताः परस्मैपदिनः। कौतिः अर्थात कुशब्दे इति धातुः अग्रे आयाति। तं धातुम् अभिव्याप्य ये धातवः सन्ति इतः यु मिश्रणे मिश्रणे च मिश्रणे अमिश्रणे च इति धातुम् आरभ्य ते सर्वे धातवः परस्मैपदिनः सन्ति। अनुदात्त्यत्वाभावात् ङित्वाभावाच्च न आत्मनेपदिनः, स्वरितेत्वाभावात् ङित्वाभावाच्च न उभयपदिनः। शेषात् कर्तरि परस्मैपदम् इति व्यवस्थया परस्मैपदिनः सन्ति। तेषु परस्मैपदिषु एकः मध्यपतितः ऊरुणुञ् आच्छादने इति धातुः ङित्वात् उभयपदी अस्ति। तम् ऊर्णुधातुं विहाय अन्ये सर्वे परस्मैपदिनः सन्ति। अवगतम्? तत्र प्रथमो धातुः वर्तते यु मिश्रणे अमिश्रणे च। मिश्रणामिश्रणयोः इत्येवमपि पाठः क्वचित् ग्रन्थे लभ्यते। यु इति धातुः वर्तते मिश्रणे अपि अर्थे अमिश्रणे, मिश्रणाभावे अर्थात पृथक् करणे, मिश्रितानां पृथक् पृथक् करणं वियोजनम् अमिश्रणं तत्रापि। अभियुक्तानां सम्मेलनं मिश्रणं मिश्रणे अपि अर्थे वर्तते। परस्पर विरोधिनौ उभौ अर्थौ स्तः। तयोः उभयोरपि अर्थयोः अयं धातुः वर्तते। उपसर्गबलेन अर्थभेदो ज्ञायते। यु धातोः रूपाणि वक्तव्यानि। लटि लकारे लटः स्थाने प्रथम पुरुषैकवचने परस्मैपदे तिवादेशे अनुबन्धलोपे यु ति तिपः सार्वधातुकत्वात् कर्तरि शप् इति शपि अधिप्रभृतिभ्यः शपः इति शपः लुकि। किम् अवशिष्टं यु ति। तिपि परे धातोः गुणः प्राप्तः सार्वधातुकार्धातुकयोः इति तं गुणं बाधित्वा वृद्ध्यर्थं सूत्रम् उपन्यस्यते। गुणं बाधित्वा वृद्धिर्भवति। सूत्रमस्ति उतो वृद्धिर्लुकि हलि। अत्र सूत्रे चत्वारि पदानि सन्ति। उतः उत् इत्यस्य षष्ठ्येकवचनं, वृद्धिः इति प्रथमैकवचनं, लुकि इति सप्तम्येकवचनं, हलि इत्यपि सप्तम्येकवचनम्। लुकि इत्यत्र या सप्तमी सा विषयसप्तमी वर्तते। अतः अर्थः कृतः लुकि अर्थात लुग् विषये। यत्र लुक् भवति विकरणस्य कुत्र अदादौ अर्थात अदादिगण पठितात् धातोः अदादिगण पठितस्य धातोः अन्त्यस्य
उकारस्य कुतः इत्यस्य अर्थः उकारस्य तपर्करणात् ह्रस्वः उकारः गृह्यते। वृद्धिः स्यात् गुणं बाधित्वा वृद्धिर्भवति। कुत्र भवति? उक्तं पीति हलादौ सार्वधातुके। अत्र सूत्रे हलि इति वर्तते, पीति इति सार्वधातुके इति च अनुवर्तेते, किंच अग्रे अस्ति न तु अभ्यस्तस्य। न इत्यपि अभ्यस्तस्य इत्यपि च एतानि चत्वारि पदानि अनुवर्तन्ते। कुतः? नाभ्यस्तस्याचि पीति सार्वधातुके। तस्मात् सूत्रात् एकम् अचि इति पदं त्यक्त्वा अन्यानि सर्वाणि पदानि अत्र सूत्रे अनुवर्त्यन्ते। तेन अयम् अर्थो जायते। हलादौ पीति सार्वधातुके परे। कस्मिन् परे? यः प्रत्ययः हलादिः, यश्च प्रत्ययः पित्। के सन्ति पितः? तिप् सिप् मिपः परस्मैपदे। एते त्रयः एव पितः सन्ति, अर्थात् तिपि सिपि मिपि। एते त्रयः अपि हलादयः सन्ति, किंच सार्वधातुकसंज्ञकाः सन्ति। कुत्र? लटि, लोटि, लङि, विधिलिङि च। एषु चतुर्षु लकारेषु इदं सूत्रं प्रवर्तितुम् अर्हति। यतोहि चतुर्षु लकारेषु प्रत्ययाः सार्वधातुकसंज्ञकाः सन्ति। तेषु तिप् सिप् मिपः पितः सन्ति, हलादयश्च सन्ति। तत्र अनेन सूत्रेण किं क्रियते? धातोः उकारस्य स्थाने प्राप्तं गुणं बाधित्वा वृद्धिर्विधीयते। उकारस्य यदि गुणः स्यात् तर्हि उकारस्य गुणः ओकारो भवेत्। अनेन सूत्रेण गुणं बाधित्वा वृद्धिर्भवति। वृद्धिः उकारस्य स्थाने कः भवति? औकारः। ओकारः गुणः, औकारः वृद्धिः। उकारः ओष्ठ्यः वर्तते। ओष्ठस्य उकारस्य स्थाने गुणः ओष्ठ्यः ओकारो भवति, वृद्धिः ओष्ठ्यः औकारो भवति। अत्र साध्यमान प्रयोगे किं रूपम् अस्ति? यु ति। यु इति उकारान्तो धातुः, तस्य अन्तः उकारः। तस्मात् उकारात् परः अस्ति ति इति प्रत्ययः। अयं ति प्रत्ययः पित् वर्तते, सार्वधातुकसंज्ञको वर्तते, किंच हलादिः वर्तते। तेन सूत्रार्थः पूर्णतया संघटितः। अतः उतो वृद्धिर्लुकि हलि इति सूत्रेण अत्र तिपि प्रत्यये परतः धातोः उकारस्य स्थाने वृद्धिर्भवति औकारः। तेन किं रूपं सिद्ध्यति? यौति। एवमेव सिपि परे वृद्धिर्भविष्यति। सिपः सकारस्य आदेशप्रत्यययोः इति मूर्धन्यादेशो भविष्यति। तेन रूपं सिद्ध्यति यौषि। उत्तमपुरुषैकवचने मिपि वृद्धौ कृतायां यौमि इति रूपम्। एकवचने प्रथमपुरुषे अपि मध्यमपुरुषे अपि उत्तमपुरुषे अपि वृद्धौ कृतायां रूपाणि सिद्ध्यन्ति। यौति, यौषि, यौमि। अन्ये प्रत्ययाः पितः न सन्ति।
सार्वधातुकसंज्ञकाः सन्ति सर्वे लडादेशाः, परन्तु पितः न सन्ति। अझेः स्थाने अन्तादेशे कृते अन्तिः हलादिरपि नास्ति, पितपि नास्ति, पिदपि नास्ति। अतः अन्येषु प्रत्ययेषु कस्मिन्नपि प्रत्यये वृद्धिर्न भवति। किंच ङित्वात् गुणोऽपि न भवति, किंति च इति गुणनिषेधात्। अजादौ प्रत्यये अन्तौ परे धातोः उकारस्य उवङ् आदेशो भवति। अन्येषु प्रत्ययेषु धातुरूपं तथैव तिष्ठति यु इति। तेन प्रथम पुरुष द्विवचने रूपं भवति युतः, प्रथम पुरुष बहुवचने अन्तादेशे यु अन्ति, उवङि आदेशे कृते युवन्ति। मध्यम पुरुष द्विवचने यूथः, बहुवचने यूथा। उत्तम पुरुष द्विवचने युवः, बहुवचने युमः इति लटि लकारे सर्वाणि रूपाणि साधयित्वा प्रदर्शितानि। यौति, युतः, युवन्ति इति त्रीण्यपि रूपाणि ग्रन्थे लिखितानि। एवमेव मध्यम पुरुषे यौषि, युथः, युधा, उत्तम पुरुषे यौमि, युवः, युमः। लिटि तु पूर्वोक्तैव प्रक्रिया वर्तते, तत्र कश्चन विशेषो नास्ति। लिटि लकारे प्रथम पुरुषैक वचने तिपि, तिपः स्थाने अणलि, अनुबंध लोपे धातोर द्वित्वे यु यु अ णलि परे णित्वात् धातोः उकारस्य अचोनिति इति वृद्धिः औकारः। यु यौ अ औकारस्य अकारे परे आवादेशः रूपं भवति यु याव। अतुषादिषु कित्वात् गुणनिषेधे उकारस्य उवङ् भवति, तेन रूपाणि भवन्ति लिटि लकारे यु याव, युयुवतुः, युयुवुः, युयविथ, युयुवथुः, युयुव, युयाव, युयव, युयुविव, युयुविम। अयमपि धातुः सेट् वर्तते। ऊदृढिदन्तैर्यौति अस्य पाठः अस्ति यौति शब्देन। तेन लिटि लकारे आर्धातुकस्य ड्वलादेः इत्यनेनैव इडागमः, न तु क्रादिनियमेन। लुटि तासः इडागमे धातोः उकारस्य तासि परे गुणे ओकारे ओकारस्य अवादेशे रूपाणि भवन्ति यविता, यवितारौ, यवितारः, यवितासि, यवितास्थः, यवितास्थ, यवितास्मि, यवितास्वः, यवितास्मः। एवमेव लृटि स्यस्य इडागमे धातोः गुणे उकारस्य ओकारे अवादेशे इकारात् परस्य स्य प्रत्ययावयव सकारस्य मूर्धन्यादेशे रूपाणि सन्ति यविष्यति, यविष्यतः, यविष्यन्ति, यविष्यसि, यविष्यथः, यविष्यथ, यविष्यामि, यविष्यावः, यविष्यामः। लोटि कुत्र भविष्यति वृद्धिः? केवलं तिपि, तिपि परे एव वृद्धिर्भवति, न तु सिपि नापि मिपि। लटि तु तिपि, सिपि, मिपि त्रिषु पित्सु प्रत्ययेषु परतः वृद्धिर्भवति, परन्तु लिटि लकारे तिपि परे एव वृद्धिर्भवति। तस्यापि तातङ्गादेश पक्षे वृद्धिर्न भवति। कस्मात् कारणात्? तातङ् ङित् वर्तते। आशिषि तातङ् भवति,
तो ह्योस्तातंगाशिष्यन्यतरस्यां तातंगस्ति ङित् ङित्वात् सह पित् न भवति। ङिच्च पिन्न पिच्च ङिन्न इति भाष्योक्तिः। तो विशेष विहितेन ङित्वेन, ङित्वं तु विशेष विहितम् अस्ति। तिप् प्रत्ययस्तु सर्वत्रापि लकारे पित् भवति, परंतु लोटी लकारे आशिषि अर्थे टिपः स्थाने तातंगादेशे तातंगः ङित्वं विशेष विहितं, तेन विशेष विहितेन ङित्वेन पित्वं बाध्यते। तातंग पित् नास्ति, अतः तत्र परे वृद्धिर्न भवति। एवमेव मध्यम पुरुषैक वचने सिपः स्थाने हि आदेशो भवति, सोपि अपित् अस्ति, पित् नास्ति, अतः पित्वा भावात् हौ परे अपि वृद्धिर्न भवति। उत्तम पुरुषैक वचने मिपः मेर्निः इति नि आदेशे कृते तस्य आडागमो भवति, आडुत्तमस्य पिच्च। स यद्यपि पित् भवति, न केवलं प्रथम पुरुषे एव अपितु प्रथम पुरुषे एक वचन उत्तम पुरुषैक वचने एव अपितु उत्तम पुरुष द्विवचने अपि बहुवचने अपि आडागमस्य पित्वात् प्रत्यय पित् भवति, किन्तु आडागमे कृते प्रत्ययः अजादिर्भवति, हलादिर् न भवति। अतः हलादित्वा भावात् मिपि अपि वृद्धिर्न भवति। केवलं प्रथम पुरुषैक वचने तातंगादेशा भाव पक्षे वृद्धिर्भवति इति स्मरणीयम्। तेन लोटी कीदृशानि रूपाणि भवन्ति? यौतु युतात्, युतां युवन्तु, युहि युतात्, युतं युत, यवानि यवाव यवाम। उत्तम पुरुषे आटः पित्वेन प्रत्ययस्य पित्वात् त्रिषु अपि वचनेषु धातोः गुणो भवति। अन्यत्र तिपं विहाय कुत्रापि गुणो न भवति ङित्वात्। पित्वा भावाच्च वृद्धिरपि न भवति। सिपि परे निपि परे वा निपि परे तु पित्वे सत्यपि हलादित्वात् वृद्धिर्न भवति। सिपि परे हलादित्वे सत्यपि अपित्वात् वृद्धिर्न भवति। तेन लोटिलकारे रूपाणि उक्तानि। इदानीं लङ् लकार विषये विचारं कुर्वन्तु। अत्र कुत्र कुत्र वृद्धिर्भविष्यति, कुत्र न भविष्यति। लोटिलकारे तिपि परे वृद्धिर्भविष्यति, सिपि परे अपि वृद्धिर्भविष्यति, किन्तु मिपि मिपः स्थाने अमादेशात् हलादित्वा भावात् तत्र वृद्धिर्न भवति। मिपः स्थाने अमादेशो भवति, तस्थस्थमिपां तान्तं तामः इति सूत्रेण। हम अजादिः प्रत्ययः अस्ति। वृद्धिः हलादौ पिति सार्वधातुके परतः भवति। अतः उत्तम पुरुषैक वचने लङि लकारे वृद्धिर्नास्ति, तत्र गुणो भविष्यति। तेन लङि कीदृशानि रूपाणि भविष्यन्ति? अयौत् अयुताम् अयुवन्, अयौः अयुतम् अयुत, अयवम् अयुव अयुम। विधिलिङ्गि तत्र तु यासुडागमो भवति। सर्वेषां प्रत्ययानां यासुट् परस्मैपदेषु उदात्तो ङिच्च, स च यासुडागमः ङित् वर्तते। यासुटः ङित्वेन प्रत्ययः ङित् संजातः, तत्रापि ङित्वेन तिप् सिप् मिपाम् अपि
पित्वं बाधितं ङिच्च पिन्न इत्युक्तेः विशेषविहितेन ङित्वेन यासुटः ङित्वं विशेषविहितम् अतिबादीनां पित्वं सामान्यतया सर्वेषु लकारेषु विहितम् अस्ति विशेषविहितेन ङित्वेन पित्वस्य बाधात् लिङ्गि लकारे कुत्रापि वृद्धिर्नास्ति किञ्च यासुटः ङित्वात् तत्र किङिति च इति निषेधात् गुणोऽपि न भवति तेन विधिलिङ्गि रूपाणि भवन्ति यूयात् यूयातां यूयुः यूयाः यूयातं यूयात यूयां यूयाव यूयाम ग्रन्थे अत्र एतस्मिन् विषये पङ्क्तिरपि अस्ति यूयाव इति लिट् लकारे रूपं लिखितं यविता लुटि लकारे इडागमं दर्शयितुं यूयात् विधिलिङ्गः प्रथमपुरुषैकवचने रूपम् इह उतो वृद्धिर्न प्रश्नः स्यात् यूयात् इत्यत्र यः तिप् प्रत्ययः सपित् वर्तते याडागमे कृते अपि यात् इति प्रत्ययः हलादिः अस्ति सार्वधातुकसंज्ञकश्च अस्त्येव अतः अत्र उतो वृद्धिर्लुकि हलि इति तिपि सार्वधातुके पिति परे वृद्धि कथं न भवति वृद्ध्यभाव कथं प्रदर्श्यते तत्र समाधानम् उच्यते इह अर्थात यूयात् इत्यत्र उतो वृद्धिर्न उतो वृद्धिर्लुकि हलि इति सूत्रेण धातोः उकारस्य वृद्धिर्नास्ति कस्मात् कारणात् नास्ति समाधानं दीयते भाष्ये पिच्च ङिन्न ङिच्च पिन्न इति व्याख्यानात् यह पित् अस्ति स ङित् न भवति यह ङित् अस्ति सः पित् न भवति अर्थात विशेष विहितेन पित्वेन ङित् बाध्यते एवमेव विशेष विहितेन ङित्वेन पित् बाध्यते अत्र किं जातं उच्यते विशेष विहितेन ङित्वेन पित्वस्य बाधात् यूयात् इत्यत्र विशेष विहितम् अस्ति यासुटो ङित्वं तेन ङित्वेन टिप्सिप् मिपां पित्वं बाधितं भवति अतः पित्वा भावात् विधिलिङ्गि लकारे तिपि सिपि मिपि एषु प्रत्ययेषु परतः वृद्धिर्नास्ति तेन वृद्ध्यभावविशिष्टं रूपं प्रदर्शितं किञ्च ङित्वात् गुणः अपि निषिध्यते किङिति च इति सूत्रेण समाहितम् आशीर्लिङ्गि उकारस्य दीर्घो भविष्यति अकृत् सार्वधातुकयोर् दीर्घः तेन रूपाणि भविष्यन्ति यूयात् यूयास्तां यूयासुः यूयाः यूयास्तं यूयास्त यूयासं यूयास्व यूयास्मान् लुङि यु धातोः लुङि अडागमे लुङस्थाने प्रथम पुरुषैकवचने तिपि चिले लुङि इति चिलौ चिले सिच् इति सिजादेशे सिचः इडागमे अ यु इ स ति तेः इकार लोपे अप्रिक्त संज्ञायाम् अप्रिक्तस्य तकारस्य ईडागमे अ यु इ स इ त अत्र धातोः उकारस्य वृद्धिर्भवति केन सूत्रेण भवति स्मर्यतां सूत्रं लुङि लकारे सिचि परे वृद्धिः केन भवति सिचि वृद्धिः परस्मै पदेषु परस्मै पद परके सिचि परे इगन्ताङ्गस्य धातोः वृद्धिर्भवति इगन्ताङ्गो धातुः वर्तते यु इति तस्य वृद्धिर्भवति उकारस्य औकारः परस्मै पद परकः सिच वर्तते परस्मै पदम् अस्ति तिप्
तत्परकः अस्ति सिच् तस्मिन् सिच् परे वृद्धौ कृतायाम् अयौ इ स इ त औकारस्य आवादेशे अयाव इ स इ त इट इति इति सकारलोपे इटः इकारस्य ईटश्च ईकारस्य द्वयोः स्थाने सवर्णदीर्घे एकादेशे वर्णसम्मेलने रूपं भवति अयावीत् अग्रे अयाविष्टाम् अयाविषुः अयावीः अयाविष्टम् अयाविष्ट अयाविषम् अयाविश्व अयाविष्मान् लृङि यथा लृटि तद्वत् स्यस्य इडागमे गुणे अवादेशे अयविष्यत् अयविष्यताम् अयविष्यन् अयविष्यः अयविष्यतम् अयविष्यत अयविष्यम् अयविष्याव अयविष्यामा भवतु। अत्र अद्य एकस्यैव धातोः कथने सर्वः समयः पूर्णतां गतः। अत्रैव भवतु पाठविरामः। ओम शान्ति शान्ति शान्तिः।